श्री हनुमान जय जय हनुमान। श्री हनुमद् रक्षास्तोत्रम्। वामे करे वैरिभिदं वहन्तं शैलं परे शृङ्खलहारटङ्कं ददानमच्छाच्च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवमाननन्दनम् उद्यदादित्यसङ्काशमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं वामहस्ते महाकृच्छ्रदशास्य करमर्थनम् उद्यद्वीक्षणकोदण्डं हनूमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजे। ॐ श्री हनुमा जय जय हनुमान।